येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवम्। अद्य वयमिदानीं ह्यस्तन मातुरुत्संख्या सम्भद्रपूर्वायाः इति सूत्रस्य ह्यः अर्धभागः समाप्तः। तस्य अवशिष्टभागेन सह अद्य वयम् आरम्भं कुर्मः। तर्हि षण्मातुरः इति रूपम् अस्माभिः दृष्टं, द्वैमातुरः इत्यपि रूपं दृष्टम् अस्माभिः, साम्मातुरः इत्यपि दृष्टं, भाद्रमातुरः अपि दृष्टं। तत्र एतस्मिन् सूत्रे एवमस्ति, तत्र वाक्यं आदेशार्थं वचनं प्रत्ययस्तु उत्सर्गेण सिद्धः इति एवमस्ति। अर्थात् एतस्य सूत्रस्य विशेषतया प्रयोजनं किम् इति अस्ति। अण्प्रत्ययः तु तस्यापत्यम् इति सूत्रेण अपि भवितुम् अर्हति। तर्हि तस्यापत्यम् इति सूत्रेण अण्प्रत्यये प्राप्ते पुनः किमर्थम् इदं सूत्रम् इति प्रश्नः। तर्हि तस्य उत्तरमेव आचार्यः वदति, तत्र आदेशार्थं वचनं, वचनं नाम सूत्रम् इत्यर्थः, वचनं नाम सूत्रम् इत्यर्थः। विशेषतया इदं सूत्रं किमर्थम्, अर्थात् तत्र उत् कृते मातुः उत् इति आदेशार्थम् इदं सूत्रं। प्रत्ययः तु उत्सर्गेण सिद्धः, सामान्येन सिद्धः। उत्सर्गम् इति उत्सर्गः नाम सामान्यम् इत्यर्थः। प्रत्ययः तु उत्सर्गेण सिद्धः, अर्थात् तस्यापत्यमिति उत्सर्गसूत्रेणैव अण्प्रत्ययः तु सिद्धः भवति। तेन कारणेन विशेषतया एतस्य आवश्यकता नाम आदेशः एतस्य उद्देशः इति उक्तम्। अनन्तरम् अपरः विषयः, अनन्तरम् अयम् उ आदेशः अण्प्रत्ययेन सहैव भवतु इति कृत्वा अत्र अण्प्रत्ययमपि विहितः। अण्प्रत्ययस्य आवश्यकता नाम अत्र अण्प्रत्यय सर्वदा उ आदेशः किमर्थम् अण्प्रत्ययेन सहैव भवतु एतदर्थम्, एतत् सूचयितुम् अस्मिन् सूत्रे इत्यपि अनन्तरम् अण् इत्यपि आचार्येण विहितः इति तस्य एतस्य सूत्रस्य वैशिष्ट्यं। तदेव आदेशार्थं वचनं प्रत्ययस्तु उत्सर्गेण सिद्धः। स्त्रीलिङ्गनिर्देशः अर्थापेक्षः। स्त्रीलिङ्गनिर्देशः मातुः उत्संख्यसम्भद्रपूर्वायाः, पूर्वायाः मातुः इति अस्ति। संख्यासम्भद्रपूर्वायाः मातुः इति, पूर्वायाः इति स्त्रीलिङ्गनिर्देशः किमर्थम् इति चेत् अयम् अर्थापेक्षः। यत्र मातृशब्दः स्त्रीलिङ्गवाची भवति तत्रैव अयं नियमः भवति। तर्हि भवतां पुनः प्रश्नः भवति, मातृशब्दः स्त्रीलिङ्गवाची इति न भवति इति वा इति। तथा अस्ति, तादृशप्रयोगाः अपि सन्ति। मातृशब्दस्य मी, मिनोति, मी इति अस्ति खलु, किम् अस्ति, माङ् माने, तत्र एवमस्ति, तत्र तत्र किमस्ति, एक प्रयोगः अस्ति, तत्र दत्तः अस्ति धान्यमाता इति प्रयोगः। धान्यमाता, धान्यमातृशब्दः। तत्र धान्यमातृशब्दे मातृ इति श्रूयते, परन्तु अयं मातृशब्दः मातृवाची अर्थवाची नास्ति। धान्यमातृ इति शब्दस्य धान्यं मिमीते इति धान्यमातृ, धान्य अन्न भवति, धान्यं भवति, उसको नापने वाला इत्यर्थे यः तस्य मापनं करोति सः,
धान्यमातृशब्दः इति अस्ति। सः पुरुषः अस्ति। धान्यमाता पुरुषः अस्ति, धान्यमाता तु स्त्री नास्ति। तत्र पश्यतु, धान्यमातृशब्दः तत्र पुल्लिङ्गशब्दः, तर्हि तत्र अयं नियमः नास्ति। तद् दर्शयितुमेव आचार्यः अत्र किं कृतवान्? आचार्यः अस्मिन् सूत्रे स्त्रीलिङ्गनिर्देशः कृतः। यत्र स्त्रीलिङ्गशब्दः मातृवाचकः स्त्रीलिङ्गशब्दः भवति तत्र अयं नियमः भवति। स्त्रीलिङ्गनिर्देशो अर्थापेक्षः, अर्थस्य अपेक्षा अस्ति। मातृवाची इति अर्थः अपेक्षितः। तेन किं भवति? यत्र मातृवाचकत्वं नास्ति तत्र अयं नियमः नास्ति। यदा तेन धान्यमातुः न, धान्यमातृशब्दः, धान्यमातृशब्दः धान्यम् इमीते इत्यर्थे धान्यमाता इति। सः पुरुषः, सः स्त्री नास्ति। तेन कारणेन मात्रार्थः अपि नास्ति तत्र। तेन कारणेन तत्र अयं किं नियमः नास्ति। कः नियमः? उत् आदेशः तत्र न भवति इत्यर्थः। इति तदेव तत्र वाक्यं स्त्रीलिङ्गनिर्देशो अर्थापेक्षः, अर्थ शब्दापेक्षः नास्ति, अर्थापेक्षः अस्ति। अत्र मातृ इति कुत्रापि शब्दः श्रूयते तत्र तत्र अयम् उत् अनन्तरम् अण् न भवति। यत्र स्त्रीनिर्देशः स्त्रीलिङ्गवाचकशब्दः अस्ति तत्रैव भवति इति आशयः। तदनन्तरं पुनः अग्रे पश्यामः। तेन धान्यमातुर्न। पुनः संख्यासम्भद्रपूर्वायाः इति किं? संख्या इति किं? तत्र उक्तम् अन्येषां तथा न भवति। यदा सौमात्रः इति उदाहरणं, सौमात्रः इति उदाहरणं। सौमात्रः इत्यत्र तत्र किमस्ति? तत्र अर्थं नास्ति। तत्र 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 अर्थापेक्षः न, तत्र शब्दापेक्षः। यत्र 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 यदा शोभनम् इत्यर्थः भवति तत्र तत्र अयं नियमः नास्ति। तत्र सं भवतु, संख्या भवतु, भद्र भवतु, तत्रैव अयं नियमः भवति, अन्यत्र न भवति। तेन कारणेन तत्र सुमातुः अपत्यम् इत्यत्र सुमात्रः इति अण् भवति, सुमात्रः इति रूपं भवति। संख्या तत्र सुमातुः पुत्रः, सुमातुः पुत्रः इत्यत्र तथा नास्ति। अन्य संख्या संभद्र एतद्विहाय अन्यत्र अन्यशब्दः पुरतः भवति, मातृशब्दात् पूर्वं भवति। मातृशब्दात् पूर्वम् अन्ये शब्दाः भवन्ति चेत् तत्र अयम् उत् न, अत्र अयं नियमः नास्ति इति दर्शयितुं तत्र आचार्यः इतरव्यावृत्तिनिमित्तं तत्र किं संभद्रपूर्वायाः इति तत्र संख्या संभद्रपूर्वायाः इति दत्तं। तेन सुमातुः अपत्यम् इत्यत्र अण् प्रत्ययः भवति, तस्यापत्यम् इति अण् प्रत्ययः भवति। सुमातृ अ इति भवति, सुमातृ अ, सुमातृ अ इति स्थिते आदिवृद्धि सौमातृ अ भवति। पुनः तत्र इकोयणचि इति अनादेशः भवति। सौमात्रः, सौमात्र इकोयणचि यणादेशः सौमात्र इति रूपं भवति। तत्र सौमात्र इति भवति। अनन्तरम् अग्रे गच्छामः। एकं रूपमस्ति द्वौमात्रेयः इति। किं रूपमस्ति? द्वैमात्रेयः इति रूपमस्ति। कथं द्वैमात्रेयः इति रूपम् अभवत् इति प्रश्नः। तत्र द्वैमात्रेयः इति कथं भवति इति। तर्हि द्वैमात्रेयः इति कथम् इति एतद् किं पश्यतु तत्र एतद् पश्यतु अत्र ननु द्वैमात्रेयः इति कथं, तथापि रूपं दृश्यते कुत्रचित्। तर्हि अत्र तत्र किमस्ति? तादृशरूपमपि अस्ति। कारणं तत्र किमस्ति? संख्यापूर्वकतया अणः उत्वस्य च दुर्वारत्वात्। यदि तत्र एवमेवं
दुर्वारः अस्ति तत्र एतदेव अस्ति चेत् कथम् एतद् रूपं भवति इति प्रश्नः। तर्हि तस्य उत्तरमस्ति शुभ्रादिगणेपि द्विमातृशब्दः पठितः अस्ति। शुभ्रादिगणे द्विमातृशब्दः पठितः अस्ति, उभयत्रापि अस्ति। अर्थात् अत्रापि संख्यायतेनापि रूपं भवति, शुभ्रादिगणे पठितत्वात् ठक् प्रत्ययः भवति। तत्र द्विमातृशब्दः शुभ्रादिगणे पठितः, तेन शुभ्रादिभ्यश्च इति सूत्रेण ठक् प्रत्ययः भवति। तत्र तेन रूपद्वयमस्ति, अर्थात् द्वैमातुरः इत्यपि रूपमस्ति, किमस्ति अपरं रूपं द्वैमात्रेयः इत्यपि रूपमस्ति, उभयत्रापि अस्ति। सो किं भवति तत्र द्विमातृ ठक् प्रत्ययः भवति, ठक् प्रत्ययस्य ए आदेशः भवति, आदिवृद्धिः भवति किति च। सो द्वै इति द्वै भवति, द्वैमातृ एय, द्वैमातृ एय इति भवति। द्वैमातृ एय इति भवति चेत् किं भवति? द्वैमातृ एय इकोयणचीति अनादेशे द्वैमात्रेय, द्वैमात्रेय इति भवति रूपम्। एतावत्पर्यन्तं तस्य विवरणम् अस्ति। इदानीं वयम् अग्रे गन्तुं शक्नुमः। तर्हि मातुरुत्सङ्ख्यासम्भद्रपूर्वायाः इति सूत्रं, संख्यादिपूर्वस्य मातृशब्दस्य उदादेशः स्यात् अण् प्रत्ययश्च द्वैमातुरः, षाण्मातुरः, साम्मातुरः, भाद्रमातुरः आदेशार्थं वचनं। किं कः आदेशः? उत् इति आदेशः। उत् आदेशार्थं वचनं, प्रत्ययस्तु उत्सर्गेण सिद्धः। स्त्रीलिङ्गनिर्देशः अर्थापेक्षः, तेन धान्यमातुः न। संख्या इति किं? सौमात्रः, शुभ्रादित्वात् द्वैमात्रेयः इति रूपं भवति। एवम् अग्रे गच्छामः वयम्। अग्रे तत्र किमस्ति? कन्यायाः कनीन च इति सूत्रम्। कन्यायाः कनीन च इति सूत्रमस्ति। कन्यायाः कनीनः इति तत्र स्त्रीभ्यो ठक् इति सूत्रमस्ति, तस्य अपवादसूत्रमस्ति एतत्। स्त्रीभ्यो ठक् इति सूत्रस्य अपवादसूत्रं पदत्रयं कन्यायाः कनीन च, अण् इति अनुवर्तते, अण् प्रत्ययविधायकं सूत्रं, कनीन इति आदेशः अपि विधीयते तत्र। अर्थात् अत्र विधेयांशः एकः तु अण् अस्ति, अण् तु शिवादिभ्यो अण् इति सूत्रात् अनुवर्तते, अनन्तरं पुनः तत्र कनीन इति विधेयांशः इति विषयद्वयं। तत्र किं भवति? षष्ठ्यन्त कन्याशब्दात् अपत्यार्थे किं भवति? कः प्रत्ययः भवति? अण् प्रत्ययः भवति इति एकः विधेयांशः। तदनन्तरं पुनः किं भवति? कन्याशब्दस्य स्थाने कनीन इति आदेशः अपि भवति इति। तदेव तत्र तत्सान्नियोगेन कनीन आदेशश्च कन्यायाः अपत्यम् इति अस्ति। कन्यायाः अपत्यं, या कन्या अविवाहिता अस्ति तस्याः यदि अपत्यं भवति तर्हि तस्य कनीनः इति तस्य व्यवहारः। कानीनः इत्युक्ते कन्यायाः अपत्यम् इति। यदा उदाहरणं महाभारते कर्णः, कुन्द्याः पुत्रः, कुन्द्याः विवाहात् पूर्वं जातः कर्णः, तर्हि कर्णः कानीनः अस्ति। एवमेवं व्यासः कानीनः। व्यासस्य माता सत्यवती अविवाहिता आसीत्, तथा जातः एषः व्यासः। तर्हि एते सर्वे कानीनाः, अर्थात् कन्यायाः अपत्यम् इति अर्थः तस्य। एवमस्ति, तत्रैव तदेव लिखितमस्ति, अतः अनूढायाः एव अपत्यम् इत्यर्थः। ऊढः इति विवाहितः इत्यर्थः, ऊढा इति विवाहिता इति स्त्रीलिङ्गे, अनूढा इति अविवाहिता इत्यर्थः। अनूढा इत्युक्ते अविवाहिता इत्यर्थे
अनूढायाः एव अपत्यम् इत्यर्थः, अन्यर्थः न भवति तत्र। तर्हि ठकः अपवादः अण् तत्संयोगेन तस्य अणः संयोगेन, तत्संयोगेन इत्युक्ते तस्य अणः संयोगेन कनीन आदेशश्च। कनीन आदेशः अपि भवति चेत् कथं भवति? कन्या इति शब्दः पश्यतु, रूपं किमस्ति? कानीनः इति रूपं। कन्यायाः अपत्यं, कन्यायाः अपत्यं कानीनः, कन्यायाः अपत्यं कानीनः। कन्या शब्दः कन्यायाः कनीनश्च इति सूत्रेण अणादेशः, तेन सह कन्या शब्दस्य स्थाने कनीन इति आदेशश्च विषय विधेयांशद्वयम् अण्णपि भवति, प्रकृतेः कनीन आदेशः अपि भवति। सो कनीन अ इति भवति, कनीन अ आदिवृद्धि, कानीन अ आदिवृद्धि भवति चेत् कानीन अ, कानीनः इति रूपम्। कानीनो व्यासः कर्णश्च, कानीनो व्यासः कर्णश्च अनूढाय एव अपत्यम् इत्यर्थः इति अस्ति। भारते व्यासः कर्णश्च कन्यायाः पुत्रौ इति प्रसिद्धम् इति मनोरमा। भारते महाभारते व्यासः कर्णश्च कन्यायाः पुत्रौ इति प्रसिद्धम्। तत्र करि कन्यायाः इति तत्र विषयः एवमस्ति, तस्यापि किञ्चित् विवरणं दत्तं। कन्यायाः अप्रादुर्भूतयौवनत्वात्, कन्या इति अत्यन्तलघुबालिका, तत्र पुंसंयोगाभावात् कथम् अपत्यसम्बन्धः इत्यतः तथा नास्ति, यौवने भवति सा परन्तु विवाहिता नास्ति इति दर्शयितुम् अनूढायाः इति अलब्धविवाहाय इत्यर्थः, अलब्धविवाहाय इत्यर्थः। एतच्च भाष्ये स्पष्टम्, एतं पूर्णं विवरणं भाष्ये उक्तमस्ति इति। अग्रे गच्छामः। अग्रिमं सूत्रं विकर्ण शुंग छगलात् वत्स भरद्वाजात्रिषु इति सूत्रम्। विकर्ण शुंग छगलात् वत्स भरद्वाजात्रिषु, अत्रापि गोत्रार्थे अस्ति। विकर्ण शुंग छगल पदत्रयम् आरम्भे किं किमस्ति? विकर्णः, शुंगः, छगलः। एतेभ्यः विकर्णशब्दात्, शुंगशब्दात्, छगलशब्दात् अपत्ये अर्थे विधेयांशः अस्ति अण्ण, अण्ण प्रत्ययः। अण्ण प्रत्ययः शिवादिभ्यो अण्णतः अनुवर्तते। तर्हि एतेभ्यः केभ्यः? विकर्ण शुंग छगल, एतेभ्यः वत्स यथाक्रमं वत्स भरद्वाज अत्रि, अत्रिषु इति अस्ति। वत्स भरद्वाज अत्रिषु अर्थात् वत्सादिशब्दैः तद्वंश्या विवक्षिता इति। तत्र पश्यतु, मनोरमां पश्यामः वयं। वत्सादिशब्दैः तदंश्याः विवक्षिताः। तत्र किमस्ति? विकर्ण शुंग छगल येभ्यः अण् स्यात् इति सूत्रार्थः। किमस्ति? विकर्ण शुंग छगल येभ्यः अण् स्यात्। तत्र वत्सवंशे भरद्वाजवंशे अत्रिवंशे च अपत्ये इत्यर्थः। एवं पूर्णं सूत्रार्थः। पश्यतु, वत्सादिशब्दैः तद्वंश्याः विवक्षिताः, तस्मिन् वंशे जातः इत्युक्ते वत्सवंशे जातस्य विकर्णस्य अपत्यम्, भरद्वाजवंशे जातस्य शुंगस्य अपत्यम्, अत्रिवंशे जातस्य छगलस्य अपत्यम् इत्यर्थेषु किं भवति? अण् प्रत्ययः भवति।
तर्हि वत्सादीनां मूलपुरुषत्वात् विकर्णेतान् प्रति अपत्यत्व असम्भव इति निरस्तम्। अर्थात् तथा यदि मूलपुरुषः वत्सः अस्ति चेत् विकर्णस्य अपत्यं न भवति इति किमपि नास्ति। तत्र तत्र एवं नियमः नास्ति, अर्थात् भवति। अर्थात् एतद् वयं पूर्वमेव पठितवन्तः। अस्तु, तत्र पश्यतु, वैकर्णो वात्स्यः वात्स्यगोत्रे जातः विकर्णः, तस्य विकर्णस्य अपत्यम् इत्यर्थे किं भवति? विकर्णस्य अपत्यम् इति वैकर्णः इति। विकर्णस्य अपत्यं वैकर्णः। एवमेव अण् प्रत्ययः। इदानीं प्रक्रिया वक्तव्या नास्ति, भवन्तः कर्तुं शक्नुवन्ति। यदा विकर्णः आदिवृद्धि वैकर्ण, यस्य च इति अकारलोपः वैकर्णः इति रूपं। तद् इदानीं बहुवारम् उक्तम्। इदानीम् अण् प्रत्ययादिकं भवति चेत् अहं प्रक्रियाम् अधिकं न वदामि, भवन्तः कुर्वन्तु। कारणम् इदानीं स्पष्टं जातं तत् प्रक्रिया। अण् प्रत्ययः भवति चेत् कथं भवति इति। अण् वैकर्णः इति रूपम्। यत्र वात्स्यगोत्रे सः नास्ति, तर्हि रूपं भवति वैकर्णी। वैकर्णी भवति अन्यः, वैकर्णिरन्यः, वैकर्णिः अन्यः। तत्र अतइञ् भवति, अतइञ्। तत्र त्रिषु स्थानेषु अपि इञ् प्रत्ययः भवति यदि तत्तद् गोत्रे नास्ति चेत्। पश्यतु, वैकर्णिः अन्यः, अतइञ् भवति चेदपि आदिवृद्धि इ, वैकर्ण इ, यस्य च इति अकारलोपः वैकर्णि इति रूपं भवति। शौङ्गो भारद्वाजः भरद्वाजगोत्रे जातस्य शुङ्गस्य अपत्यम्। किमस्ति? भरद्वाजगोत्रे जातस्य शुङ्गस्य अपत्यम् इत्यर्थे शुङ्गशब्दात् अण् प्रत्ययः। शुङ्गशब्दात् अण् प्रत्ययः। शुङ्गशब्दात् अण् प्रत्ययः भवति चेत् किं भवति? शौङ्गः भवति। आदिवृद्धि शौङ्ग, यस्य ऋचाकारलोपः शौङ्गः। यदि भरद्वाजगोत्रे नास्ति चेत् इञ् प्रत्ययः शौङ्गी। शौङ्गिः अन्यः इत्युक्ते अत इञ् इति यदा वैकर्णी इव शौङ्गी भवति, अत्र औ भवति। अस्तु, छागलः आत्रेयः इत्युक्ते आत्रेयवंशे जातः छगलः, तस्य अपत्यं छागलः इति। आत्रेयगोत्रे जातः चेत् छागलः, तत्रापि आदिवृद्धि छागल छागल। छागलिरन्यः अर्थात् अत्रे गोत्रे नास्ति चेत् छागलिः, अत इञ् इति छागलि। तत्र केचन जनाः शुङ्गस्य स्थाने शुङ्गा इति आकारान्त स्त्रीलिङ्गशब्दं पठन्ति। केचन तत्र एवं पठन्ति। केचित् तु शुङ्गाः इति आपन्दं पठन्ति। तेषां ठक् प्रत्युदाहरणम् इति। तेषां तु अण् भवति। शुङ्गा इति भवति चेत् तेषां शुङ्गा इति ये पठन्ति तेषां प्रत्युदाहरणं किं भवति? शौङ्गेयः, शौङ्गी न भवति। यदि आकारान्तशब्दं ये पठन्ति शुङ्गा इति, तेषां कृते आपन्तशब्दं पठन्ति केचन अत्र सूत्रे। केचन तत्र विकर्ण शुङ्गाच्छकलात् वत्सपात्र इति पठन्ति, दीर्घान्त आपन्तशब्दं पठन्ति। यदि आपन्तशब्दम् अप्रत्यान्तशब्दं पठन्ति चेत् तेषां प्रत्युदाहरणं किं न भवति? शौङ्गिः न भवति। प्रत्युदाहरणं तेषाम् अण् न भवति। यदि आपन्तः भवति,
शुङ्गा इति दीर्घः भवति तत्र अतैञ् इति सूत्रस्य प्रवृत्तिः न भवति। शुङ्गा इति दीर्घः भवति चेत् अतैञ् न भवति, कारणम् अतैञ् ह्रस्व अकारान्तम्। अत्र दीर्घः करणीयः भवति। तत्र दीर्घान्तशब्दः अस्ति, आपन्तः अस्ति चेत् स्त्रीभ्यो ढक्, स्त्रीभ्यो ढक् इति सूत्रेण ढक् प्रत्ययः किति च इति आदिवृद्धि शौङ्ग ढक् प्रत्ययस्य ए आदेशः शौङ्ग एय यस्य इति च इति अकारलोपः शौङ्ग एय शौङ्गेय। इति दृश्यते। अग्रे पीलायाः वा इति अस्ति। पीलायाः वा तन्नामिकाणां बाधित्वा द्व्यचः इति ठगि प्राप्ते पक्षे अण्विधीयते इति तत्र दृश्यते। किमस्ति तत्र अपत्ये पीलायाः अपत्यार्थे अण् प्रत्ययः स्यात्। अपत्ये अण् इति शेषः। पीला नाम काचित् मानुषी। पीला नाम काचित् मानुषी इति अस्ति। अर्थात् तत्र पीला इति कस्यचित् नाम। तत्र अण् प्रत्ययः तु भवितुम् अर्हति। तन्नामिका तत्र पूर्वं वयं सूत्रं पठितवन्तः किम् एतदेव तन्नामिकाणं बाधित्वा इति। तन्नामिकाणं बाधित्वा इति अणं बाधित्वा कम् अणं बाधित्वा तन्नामिका अणं बाधित्वा। तन्नामिका अणं बाधित्वा इत्युक्ते अवृद्धाभ्यो नदी मानुषी तन्नामिकाभ्यः इति सूत्रम्। तत् सूत्रं स्मरतु, ह्यः वयं पठितवन्तः। अवृद्धाभ्यो नदी मानुषीभ्यः तन्नामिकाभ्यः इति। तत्र मानुषी नामवाची अस्ति। तत्र पीला इति वयं दृष्टवन्तः। तत्र प्रत्युदाहरणे वा कुत्रापि अयं शब्दः आगतः अस्ति। तन्नामिका इति सूत्रेण पूर्वोक्त अणं बाधित्वा किं भवति अत्र द्व्यचः इति एकं सूत्रमस्ति। द्व्यचः इति सूत्रेण ढक् प्रत्ययः विद्यते। द्वि अच् यस्मिन् शब्दे अस्ति। अत्र द्वि अच् अस्ति। पी इति ईकारः, ला इति आकारः। तर्हि द्विस्वरः, स्वरद्वयमस्ति अत्र। तर्हि द्व्यचः इति सूत्रेण ठक् भवति, ठक् प्रत्ययः भवति। तर्हि पश्यतु, प्रथमम् अण् भवति। आवृद्धाभ्यः इति सूत्रेण तम् अणं बाधित्वा द्व्यचः इति ठक् प्रत्ययः भवति। तं बाधित्वा विकल्पेन अत्र अण् विद्यते अनेन सूत्रेण। अर्थात् ठक् प्रत्ययं बाधित्वा तत्र बाधित्वा न प्राप्ते पक्षे अण् विधीयते। अयं विकल्पेन अत्र अण् प्रत्ययः। विकल्पेन अण् प्रत्ययः तत्र। तर्हि एकं रूपम् अण् प्रत्ययान्तं रूपं भवति, अपरं रूपं ठक् प्रत्ययान्त रूपं भवति। कारणं यदि अण् नास्ति चेत् ठक् वैकल्पिकं रूपं। तर्हि पीला नाम काचित् मानुषी इति अस्ति। तर्हि पीलायाः अपत्यम्। अनन्तरं वा इति किमर्थं? वा इति एतदर्थमस्ति अत्र अनेन अणा तदेव वाग्रहणाभावे तु अनेन अणा नित्यमेव ठगो बाधः स्यात् इति। पश्यतु, वाग्रहणाभावे अनेन अणा नित्यमेव ठगो बाधः स्यात् इति अस्ति। तर्हि तत्र किं भवति पश्यतु, तत्र पीलायाः अपत्यम् इत्यर्थे
प्रथमं तु आवृद्धाभ्य इति अनुभवति। द्यचः इति सूत्रेण तस्य बाधा भवति, ठक् भवति। तन् ठक् प्रत्ययं विकल्पेन अनेन सूत्रेण तत्र अण् भवति, तं बाधित्वा ठक्। तर्हि पीला अण् किं भवति? पीला अण्, नकारस्य लोपः। पीला अ, पीला अ, आद्वृद्धि पैल अ, पैल अ, पैल अ, यस्यति चेत् अकारलोपः पैलः इति रूपं भवति। पैलः, पीलायाः अपत्यं पैलः। हाँ, तत्र अण् प्रत्ययः पीलायाः इति सूत्रेण अण् प्रत्ययः विकल्पेन भवति। तर्हि विकल्पाभावे, विकल्पेन अण् अभावे, अणभावपक्षे पीलशब्दात् द्व्यचः इति सूत्रेण, अयं द्विचः, द्व्यचः, द्व्यचः इति सूत्रेण कः प्रत्ययः? ठक् प्रत्ययः, ठक् प्रत्ययः। तर्हि किं भवति? पीला ठक्, पीला ठक्, पीला ठक् इति भवति। पीला ठक् इति भवति चेत् किं भवति? ये ए आदेशः, आयनेय, आयनेयनीयः इति ए आदेशः। आयनेयनीयः इति ए आदेशः। तर्हि किं भवति? एय पैल, पैल एय, यस्यति चेत् अकारलोपः पैल एय, पैलेय इति रूपं भवति। पैलेयः, पैलेयः इति रूपं भवति। ठीक है। ठक् च मण्डूकात् इति अग्रिमं सूत्रं। ठक् च मण्डूकात्, ठक् प्रत्ययः च भवति। मण्डूको नाम कश्चन, कस्यचित् नाम अस्ति मण्डूकः। कस्यचित् नाम अस्ति अत्र। मण्डूकस्य अपत्यं, मण्डूकस्य अपत्यमिति, मण्डूक इति प्राणिनः अपत्यं नास्ति, मण्डूको नाम कश्चन। माण्डूकः, माण्डुक्यः, पुरातनकालस्य बहु फैशन् नामानि भवन्ति एते सर्वे। मण्डूकः इति तत्र मण्डूकेन कृतं स्यात् माण्डूक्यम् इति भवति खलु। माण्डूक्य उपनिषत् इति अस्ति खलु। ठक् च मण्डूकः तत्र मण्डूको नाम ऋषिः, मण्डूको नाम ऋषिः। विकल्पेन ठक् प्रत्ययः भवति पक्षे इञिति इति। पक्षे इञ् अर्थात् विकल्पेन तत्र ठक् च इति चकारग्रहणे प्रत्ययः भवति। विकल्पेन अस्ति ठक् च मण्डूकात् चादण्, चादण् इत्युक्ते सूत्रे चकारग्रहणेन, सूत्रे चकारग्रहणेन समर्थ मण्डूक प्रातिपदिकात् अपत्यार्थे किं भवति? एकं तु ठक् प्रत्ययः भवति, सूत्रे चकारग्रहणेन विकल्पेन अण् प्रत्ययः भवति, अत इञ् इति सूत्रेण इञ् प्रत्ययोऽपि भवति। अस्मात् शब्दात् आदि प्रत्ययत्रयं किं किमस्ति? अण्, ठक्, इञ्। अण् प्रत्ययः भवति चेत् किं रूपं? ठक् प्रत्ययस्य पश्यामः। ठक् प्रत्यये किं रूपं? माण्डूकेयः, मण्डूकस्य अपत्यं, मण्डूकस्य अपत्यम् इत्यर्थे
माण्डूकेयः जानन्ति अभिवृद्धि माण्डूक एय यस्यति च इति अकारलोपः माण्डूकेयः अण् प्रत्ययः भवति चेत् माण्डूकः मण्डूकस्य अपत्यम् इत्यर्थे मण्डूक अ अण् आदिवृद्धि माण्डूक अ माण्डूक अत इञ् माण्डूकी प्रत्ययः आदिवृद्धि माण्डूकी इति रूपं भवति एवं